ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णपरमात्मने नमः प्रीत्या दैत्यस्तपदनुमहप्रेक्षणान् सर्वधा वि त्वामाराध्यन्नजिद रजयनिञ्जलिन् सञ्जगाद मत्तत् किम् देशमभिलषितम् विप्रसूनो वदत्वम् वित्तं भक्तं भवनमवनीं वापि सर्वं प्रदास्ये तामक्षीणाम् बेलिगिरमुपाकर्ण्यकारुण्यपूर्णोऽप्यल्स्योत्सेवम् शमयितुमना दैत्यवंशं प्रशंसन् भूमिं पादत्रय परिमिदाम् प्रार्थयामासिधत्वम् सर्वं देही दिदु निगदिदे कस्य हास्यं न वास्यान् विश्वेशं मां त्रिपदमिहगिं याजसे बालिशस्त्वं सर्वां भूमिं वृणु किममुनेत्यालभ त्वां सदृप्यन् यस्माद्दर्पा त्रिपदपरिपूर्त्यक्षमक्षेपवादान् बन्धं चासापगमददर्हो विगाढो गाढोपशान्त्यै पादत्रय्या यदि न मुदितोऽविष्टवैर्नापि तुष्ये इत्युक्तेऽस्मिन् वरद भवदे धातुकामेधतोऽयम् दैत्याचार्यस्तपखनुपरीक्षाति जा न प्रेरणार्थम् मादेयम् हरिरयमिति व्यक्तमेवा याजत्येवं यदि स भगवान् पूर्णकामोऽस्मि सोऽहम् दास्यामेव स्थिरमिति वदन् काव्यशब्दोऽ दैत्य विन्ध्यावल्या निज दयिदया दत्त पद्याय चित्रं चित्रं सकलमपि स प्रापयतो निःसन्देहं दिदि गुलपदौदयशेषार्पणं तन् व्यादन्वाने मुमुजिरिषय सामरापुष्पवर्षम् दिव्यं रूपं तपजददिदम् पश्यताम् विश्वभाजाम् उच्चैरुच्चैरवधदवधीकृत्य विश्वाण्डभाण्डम् तोल्पादाग्रं निजपदगदं पुण्डरीगोल्भवोऽसौ ോയസുനജ്ജലം വിശ്വലോകാൻ ഹർഷോൽക്കഷാൽസുബു നേഖേചരൈ ഉത്സവേസ് ഭേരിൻ നിഗ്നൻ